आचार्येन्द्रं करकलितचिन्मुद्रमानन्दमूर्तिम्। स्वात्वा रामं मुदितवदनं दक्षिणामूर्तिमीडे। विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतम्। पश्यन्नात्मनि मायाया बहिरिवोद्भूतं यथा निद्रया। यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम्। तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राज्ञिर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्रचित्रीकृतम्।